इम्रें क्लेम क्लाऊंग कम कना पता ये नमः परावरा दशर्व जनम मेव शमान यस्वाहा ओम इम्रें श्रेम श्रीमात्रेन नमः शिव शक्तिय करुपिन्ये नमः नमः शिवाय ओम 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 श्रीगुरु भयो नमः हमोगिल चरल वेनु गोपाल दत्तात्रेय नमः ओम श्री रागवेन्द्राय नमः ये रागवेन्द्रास्सकम जयतुङ्गातटवसते वरमन्त्रालयमूर्ते कुरु करुणामय भीते परिमल तथ कीटे जयतुङ्गातटवसते वरमन्त्रालय मूते कुरुकरुणामय भीते परिमल तथ तव पदाचन सत्ते तव नामामृत मत्ते दिश दिव्यां दृश्य मूर्ति तव संतत भक्ते कृत गीता सुविवृत्ते कवि जन संसु तव कुरु वसतिं मम चित्ते परिवृत भक्ता योगी योगींद्रातपादे योगीजनापमो किन्वयचंद्रे रमता मम हृदय तप्तु कंचन सदृशे दंडकमंडलहते जपमरभूषे रमता मम हृदय श्रीरामितचिते तासाय अंबर युक्ते श्री तुलसी मणि माले रामstam मम हृदयम मद्व मुनीदित तत्वम व्याख्यां परिवारे ही देहं मे संकट परिहारम वैनिक वंसोत्तम सं वरवेद्वान्मणिमान्यं वरदान्ये कल्पतरुं वन्दे गुरुराजं सुषमेन्द्रार्यकुमार्यै कुमारै विन्दे विन्देन्द्रै भि, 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 विन्देन्द्रै गुरुभक्त्या रचिता श्रीगुरुगाधा सज्जनमोदकरी इति ेन्द्रतीर्थविरचित श्रीराघवेन्द्रास्तकं सम्पूर्णम् ॐ श्रीराघवेन्द्राय नमः ॐ श्रीराघवेन्द्राय नमः ॐ श्रीराघवेन्द्राय नमः श्रीराघवेन्द्रमङ्गलास्तकम् श्रीमद् रामपादारविन्दमधुपहा श्रीमद्वंशाधिपहा सचिष्योडुगणोडुपः कृतजगद्वीराणसत्पादपः अत्यर्धं मनसा पापान्धकारातपः प्रेमसद्गुरुराघवेन्द्रय चिरट् कुर्या ध्रुवं मङ्गलं प्रेमद्रामपादारवेन्दमधुपः श्रीमद्वं चाधिपः तच्छ्योडुगणोडुपः श्रितजगद्गीर्वाणसत्पादपः अत्यर्धं मनसा कृताच्युत जपः ए मां सत्गुरु राघवेंद्र यति मंगलम कर्मां देवेन्द्र सुदेन्द्र सद्गुरु करम भूजोद्भव संददम प्राज्य ध्यान वशीकृत अखिल जगद्वास्तव्य लछिदवह सत्यास्त्रादि विदूषक अखिल मृषावादि भकंठिरवह हेमत्सद्गुरुराघवेन्द्रयतिराट् कुर्य ध्रुवं मङ्गलम् सालङ्कारककाव्यपातं जलत्रयद्यत्रयत्रयद्मृतिजैमिनीयकवितासङ्केत पारं गतः विप्रक्षत्र मुखरानेकप्रजा मुखरानेकप्रजासेवितः हेमत्सद्गुरुराघवेन्द्रयतिराकुर्या ध्रुवं मङ्गलं रङ्गोत्तुङ्गतरङ्गमङ्गलकर श्री तुङ्गभद्रातटं प्रत्यक्षद्विपुजिजपुङ्गवालय लसन्मन्त्रालय खे पुरे नवेन्द्रोप नव्येन्द्रोपलनीलभव्यकरसद्वृन्दावनान्तर्गतः हेमसद्गुरुराघवेन्द्रयतिरपुर्याध्रुवं मङ्गलं विद्वद्राजशिरः किरीटकचितानर्घो नभ्योरु रत्नप्रभा राघाघूघः पादुकद्वयचरः पद्माक्षमालादरः पार्श्वद्दण्डकमण्डलोज्ज्वलकरो रक्ताम्बराडम्बरः श्रीमत्सद्गुरुराघवेन्द्रयतिराकुर्या ध्रुवं मङ्गलं यद्वृन्दावनसत्प्रदक्षिण नमस्काराभिषेकस्तुति ध्यानाराधन मृद् मृद्विलेपनमुखाने कोपचारान् सदा का सदाकारंकारमभिप्रयन्ति च चतुरो लोकाकुमर्दां सदा कारं कारं हिमा सद्गुरु राजेंद्र ये तेरा कुरियाद्रोवं मंगलं वेदव्यासं मुनीसं मत वये तेरा ठेकार क्या वाक्याम्रोतं यात्वा अद्वैतमतं घाला घाला सामं चेत्वा

श्रीमन्त्रं श्रीमत्सद्गुरुराघवेन्द्रयतिराकुर्याद्रुवं मङ्गलं यः सन्ध्यास्वनिशं गुरोर्गुरोर्यतिपते तन्मङ्गलस्याष्टकं सद्यपापहरं स्वसेविदुषां भक्त्यैतथाभाषितं भक्त्या भक्तिसुसम्पदं शुभपदं दीर्घायुरारोग्यकम् कीर्तिं पुत्रकलत्रभन्धव सुहृन्मूर्तिप्रयाति ध्रुवम् इति श्रीमदप्पणाचार्यकृतं राघवेन्द्रमङ्गलाष्टकं सम्पूर्णं श्लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु श्लोका समस्ता सुखिनो भवन्तु ॐ शान्ति शान्ति शान्तिः स्वस्ति ॐ श्रीराघवेन्द्राय नमः thank you